प्रियमित्राणि, नमस्कारः। दशमकक्षायाः शेमुषी इति पाठ्यपुस्तकस्य अनुशिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। अद्य वयं शेमुषी इति पुस्तकस्य पञ्चमं पाठं पठामः। पञ्चमस्य पाठस्य अनुशिक्षणे भागत्रयम् अस्ति। आदौ वयं प्रथमं भागं पठामः। एतस्य पञ्चमस्य पाठस्य नाम अस्ति जननी तुल्यवत्सला इति। आदौ वयं एतस्य पाठस्य भूमिकां पठामः। महर्षि वेदव्यासः महाभारतम् इति नामकम् ऐतिहासिकं ग्रन्थं विरचितवान्। अस्मिन् ग्रन्थे 18 पर्वाणि सन्ति। अयं पाठः महाभारतस्य वनपर्व इत्यस्मात् संगृहीतः अस्ति। अस्मिन् पाठे एका कथा अस्ति। इयं कथा सर्वेषु प्राणिषु समदृष्टिभावनां प्रबोधयति। अस्याः कथायाः अभीप्सितः अर्थः अस्ति यत् समाजे विद्यमानान् दुर्बलान् प्राणिनः प्रति अपि मातुः वात्सल्यं प्रकर्षेण भवति इति। अधुना वयं पाठं पठामः। कश्चित् कृषकः बलीवर्दाभ्यां क्षेत्रकर्षणं कुर्वन्नासीत्। तयोः बलीवर्दयोः एकः शरीरेण दुर्बलः जवेन गन्तुमशक्तश्चासीत्। अतः कृषकः तं दुर्बलं वृषभं तोदनेन नुद्यमानः अवर्तत। सः वृषभः हलमूढ्वा गन्तुमशक्तः क्षेत्रे पपात। क्रुद्धः कृषीवलः तमुत्थापयितुं बहुवारं यत्नमकरोत्, तथापि वृषः नोत्थितः। भूमौ पतितं स्वपुत्रं दृष्ट्वा सर्वधेनूनां मातुः सुरभेः नेत्राभ्यामश्रूणि आविरासन्। सुरभेरिमामवस्थां दृष्ट्वा सुराधिपः तामपृच्छत्, अयि शुभे, किमेवं रोदिषि? उच्यताम् इति। सा च विनिपातो नवः कश्चित् दृश्यते त्रिदशाधिप। अहं तु पुत्रं शोचामि तेन रोदिमि कौशिक। भो वासव, पुत्रस्य दैन्यं दृष्ट्वा अहं रोदिमि। सः दीन इति जानन्नपि कृषकः तं बहुधा पीडयति। सः कृच्छ्रेण भारमुद्वहति। इतरमिव धुरं वोढुं सः न शक्नोति। एतद् भवान् न पश्यति इति प्रत्यवोचत्। भद्रे, नूनं सहस्राधिकेषु पुत्रेषु सत्स्वपि तव अस्मिन्नेव एतादृशं वात्सल्यं कथम् इति इन्द्रेण पृष्टासुरभिः प्रत्यवोचत्। यदि पुत्रसहस्रं मे सर्वत्र सममेव मे, दीनस्य तु सतः शक्र पुत्रस्याभ्यधिका कृपा। बहून्यपत्यानि मे सन्तीति सत्यं, तथाप्यहमेतस्मिन् पुत्रे विशिष्य आत्मवेदनामनुभवामि। यतो हि अयमन्येभ्यो दुर्बलः। सर्वेष्वपत्येषु जननी तुल्यवत्सला एव, तथापि दुर्बले सुते मातुः अभ्यधिका कृपा सहजैव इति। सुरभिवचनं श्रुत्वा भृशं विस्मितस्याखण्डलस्यापि हृदयमद्रवत्। स च तामेवमसान्त्वयत्, गच्छ वत्से, सर्वं भद्रं जायेत। अचिरादेव चण्डवातेन मेघरवैश्च सह प्रवर्षः समजायत।
लोकानां पश्यताम् एव सर्वत्र जलोपप्लवः सञ्जातः। कृषकः हर्षातिरेकेण कर्षणविमुखः सन् वृषभौ नीत्वा गृहमगात्। अपत्येषु च सर्वेषु जननी तुल्यवत्सला पुत्रे दीने तु सा माता कृपार्द्रहृदया भवेत् कृपार्द्रहृदया भवेत्। अधुना वयं पाठं विस्तरेण पठामः। अस्य पञ्चमस्य पाठस्य शीर्षकम् अस्ति जननी तुल्यवत्सला इति। अत्र पाठशीर्षके पदद्वयम् अस्ति। पाठशीर्षकस्य पदपरिचयं भावार्थं च पश्यामः। जननी जननी इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं। माता इति अर्थः। तुल्यवत्सला तुल्यवत्सला इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं। समानेन स्नेहेन युक्ता इति अर्थः। तुल्यवत्सला इति एकं समस्तं पदम् अस्ति। अस्य विग्रहः तुल्यं वत्सलं यस्याः सा इति। अत्र बहुव्रीहिः समासः अस्ति। अधुना वयं पाठशीर्षकस्य भावावबोधनं पश्यामः। जननी कीदृशी अस्ति? जननी तुल्यवत्सला अस्ति। तुल्यवत्सला अर्थात् सर्वेषु पुत्रेषु समानेन स्नेहेन युक्ता। एवं जननी तुल्यवत्सला इति पाठशीर्षकस्य सर्वेषु पुत्रेषु समानेन स्नेहेन युक्ता माता इति अर्थः। अधुना वयं पाठस्य पदपरिचयं भावार्थं च जानीमः। कश्चित् कृषकः बलीवर्दाभ्यां क्षेत्रकर्षणं कुर्वन्नासीत्। तयोः बलीवर्दयोः एकः शरीरेण दुर्बलः जवेन गन्तुमशक्तश्चासीत्। अतः कृषकः तं दुर्बलं वृषभं तोदनेन नुद्यमानः अवर्तत। इदानीम् एतस्य पदपरिचयं भावार्थं च पश्यामः। कश्चित् इति अव्ययं, कोऽपि इति अर्थः। अत्र कः चित् कश्चित् इति विसर्गसन्धिः अस्ति। कृषकः कृषक इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं। कृषीवलः इति अर्थः। बलीवर्दाभ्यां बलीवर्द इति अकारान्तस्य पुल्लिङ्गशब्दस्य तृतीयाविभक्तेः द्विवचनान्तं रूपं। वृषभाभ्याम् इति अर्थः। क्षेत्रकर्षणं क्षेत्रकर्षण इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं। क्षेत्रस्य कर्षणम् इति अर्थः। क्षेत्रकर्षणम् इति एकं समस्तं पदम् अस्ति। अस्य विग्रहः क्षेत्रस्य कर्षणम् इति। अत्र षष्ठी तत्पुरुषः समासः अस्ति। कुर्वन् कुर्वत् इति तकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। अत्र कृ धातुः शत्रुप्रत्ययः कुर्वत् इति
प्रातिपदिकम् अस्ति। आसीत् अस इति परस्मैपदिनः धातोः कर्तरि लङ् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम्। तयोः तद् इति दकारान्तस्य सर्वनाम्नः पुल्लिङ्गशब्दस्य सप्तमी विभक्तेः द्विवचनान्तं रूपम्। अर्थात् वृषभयोः इति। बलिवर्दयोः बलिवर्द इति अकारान्तस्य पुल्लिङ्गशब्दस्य सप्तमी विभक्तेः द्विवचनान्तं रूपम्। वृषभयोः इति अर्थः। एकः एक इति अकारान्तस्य संख्याविशेषणस्य पुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। शरीरेण शरीर इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपम्। देहेन इति अर्थः। दुर्बलः दुर्बल इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। बलहीनः इति अर्थः। जवेन जव इति अकारान्तस्य पुल्लिङ्गशब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपम्। वेगेन इति अर्थः। गन्तुम् इति तुमुन्नन्तम् अव्ययम्। चलितुम् इति अर्थः। अत्र गमधातुः तुमुन् प्रत्ययः अस्ति। अशक्तः अशक्त इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। असमर्थः इति अर्थः। च इति समुच्चयात्मकम् अव्ययम्। अतः इति अव्ययम्। एतस्मात् कारणात् इति अर्थः। तम् तद् इति दकारान्तस्य सर्वनाम्नः पुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। अर्थात् वृषभम्। दुर्बलम् दुर्बल इति अकारान्तस्य पुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। बलहीनम् इति अर्थः। वृषभम् वृषभ इति अकारान्तस्य पुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। बलीवर्दम् इति अर्थः। तोदनेन तोदन इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपम्। कष्टप्रदानेन इति अर्थः। नुद्यमानः नुद्यमान इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। बलेन नीयमानः इति अर्थः। अत्र णुद धातुः कर्मणि शानच् प्रत्ययः नुद्यमान इति प्रातिपदिकम् अस्ति। अवर्तत वृत इति आत्मनेपदिनः धातोः कर्तरि लङ् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम्। वर्तते स्म इति अर्थः। अधुना एतस्य भावावबोधनं पश्यामः। कश्चित् कृषकः बलिवर्दाभ्यां क्षेत्रकर्षणं कुर्वन् आसीत् इति वाक्ये किं क्रियापदम् अस्ति? कश्चित् कृषकः बलिवर्दाभ्यां क्षेत्रकर्षणं कुर्वन् आसीत् इति वाक्ये आसीत् इति क्रियापदम् अस्ति।
कृषकः किं कुर्वन् आसीत्? कृषकः क्षेत्रकर्षणं कुर्वन् आसीत्। कृषकः क्षेत्रकर्षणं काभ्यां कुर्वन् आसीत्? कृषकः क्षेत्रकर्षणं बलिवर्दाभ्याम् अर्थात् वृषभाभ्यां कुर्वन् आसीत्। किम् उभौ वृषभौ समानौ? न, तयोः एकः वृषभः शरीरेण दुर्बलः आसीत्। दुर्बलः वृषभः किं कर्तुं न शक्नोति स्म? दुर्बलः वृषभः जवेन अर्थात् वेगेन गन्तुं न शक्नोति स्म। यदा वृषभः वेगेन गन्तुं न शक्नोति स्म तदा कृषकः किं कृतवान्? यदा वृषभः वेगेन गन्तुं न शक्नोति स्म तदा कृषकः दुर्बलं वृषभं बलपूर्वकं नीतवान्। कृषकः दुर्बलाय वृषभाय किं दत्तवान्? कृषकः दुर्बलाय वृषभाय कष्टं दत्तवान्। अधुना वयं पाठस्य अग्रिमं भागं पश्यामः। सः वृषभः हलमूढ्वा गन्तुमशक्तः क्षेत्रे पपात। क्रुद्धः कृषीवलः तमुत्थापयितुं बहुवारं यत्नमकरोत्, तथापि वृषः नोत्थितः। अधुना एतस्य पदपरिचयं भावार्थञ्च पश्यामः। वृषभः वृषभ इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। बलिवर्दः इति अर्थः। हलम् हल इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य द्वितीयाविभक्तेः एकवचनान्तं रूपम्। लाङ्गलम् इति अर्थः। ऊढ्वा इति क्त्वान्तम् अव्ययम्। वहनं कृत्वा इति अर्थः। अत्र वह धातुः क्त्वा प्रत्ययः अस्ति। क्षेत्रे क्षेत्र इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपम्। कृषिक्षेत्रे इति अर्थः। पपात पत इति परस्मैपदिनः धातोः कर्तरि लिट् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम्। पतितवान् इति अर्थः। क्रुद्धः क्रुद्ध इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। कुपितः इति अर्थः। कृषीवलः कृषीवल इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। कृषकः इति अर्थः। उत्थापयितुम् इति तुमुन्नन्तम् अव्ययम्। उत्थापनं कर्तुम् इति अर्थः। अत्र उद् उपसर्गः स्था धातुः तुमुन् प्रत्ययः अस्ति। बहुवारम् इति अव्ययम्। अनेकवारम् इति अर्थः। यत्नं यत्न इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य द्वितीयाविभक्तेः एकवचनान्तं रूपम्। प्रयासम् इति अर्थः। अकरोत् कृ इति परस्मैपदिनः धातोः कर्तरि लङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम्। कृतवान् इति अर्थः। तथापि इति अव्ययम्। अत्र तथा अपि इति
सवर्णदीर्घसन्धिः अस्ति। वृषः वृष इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। वृषभः इति अर्थः। नोत्थितः न उत्थितः अत्र गुणसन्धिः अस्ति। न इति निषेधार्थकम् अव्ययम् अस्ति। उत्थितः उत्थित इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। उत्थितवान् इति अर्थः। अत्र उद् उपसर्गः स्था धातुः क्त प्रत्ययः उत्थित इति प्रातिपदिकम् अस्ति। अधुना एतस्य भावावबोधनं पश्यामः। सः वृषभः हलम् ऊढ्वा गन्तुम् अशक्तः क्षेत्रे पपात इति वाक्ये किं क्रियापदम् अस्ति? सः वृषभः हलम् ऊढ्वा गन्तुम् अशक्तः क्षेत्रे पपात इति वाक्ये पपात इति क्रियापदम् अस्ति। पपात अर्थात् पतितवान् इति। पपात इति क्रियापदस्य किं कर्तृपदम् अस्ति? पपात इति क्रियापदस्य सः वृषभः इति कर्तृपदम् अस्ति। वृषभः कीदृशः आसीत्? वृषभः अशक्तः आसीत्। अशक्तः वृषभः किं कर्तुं न शक्नोति स्म? अशक्तः वृषभः गन्तुं न शक्नोति स्म। वृषभः कथं गन्तुं न शक्नोति स्म? वृषभः हलम् ऊढ्वा गन्तुं न शक्नोति स्म। अशक्तः वृषभः कुत्र पतितवान्? अशक्तः वृषभः क्षेत्रे पतितवान्। क्रुद्धः कृषीवलः तम् उत्थापयितुं बहुवारं यत्नम् अकरोत् इति वाक्ये अकरोत् इति कीदृशं पदम् अस्ति? क्रुद्धः कृषीवलः तम् उत्थापयितुं बहुवारं यत्नम् अकरोत् इति वाक्ये अकरोत् इति क्रियापदम् अस्ति। अकरोत् अर्थात् कृतवान्। अकरोत् इति क्रियापदस्य कर्तृपदं किम् अस्ति? अकरोत् इति क्रियापदस्य कृषीवलः इति कर्तृपदम् अस्ति। कृषीवलः कीदृशः आसीत्? कृषीवलः क्रुद्धः आसीत्। क्रुद्धः इति विशेषणपदम् अस्ति। कृषीवलः इति विशेषपदम् अस्ति। कृषीवलः किं कृतवान्? कृषीवलः यत्नं कृतवान्। कृषीवलः किं कर्तुं यत्नं कृतवान्? कृषीवलः वृषभम् उत्थापयितुं यत्नं कृतवान्। किं कृषीवलः वृषभम् उत्थापयितुं एकवारं यत्नं कृतवान्? न, कृषीवलः वृषभम् उत्थापयितुं बहुवारं यत्नं कृतवान्। तथापि वृषः नोत्थितः इति वाक्ये वृषः इति कर्तृपदम् अस्ति। वृषः अर्थात् वृषभः। वृषः इति कर्तृपदस्य क्रियारूपेण प्रयुक्तं पदं किम् अस्ति? वृषः इति कर्तृपदस्य क्रियारूपेण प्रयुक्तं पदम् उत्थितः इति अस्ति। यद्यपि कृषीवलः बहुवारं यत्नं कृतवान् तथापि कः न उत्थितः? यद्यपि कृषीवलः बहुवारं यत्नं कृतवान्
तथापि वृषभः न उत्थितः। अधुना वयं पाठस्य अग्रिमं भागं पश्यामः। भूमौ पतितं स्वपुत्रं दृष्ट्वा सर्वधेनूनां मातुः सुरभेः नेत्राभ्यामश्रूणि आविरासन्। सुरभेरिमामवस्थां दृष्ट्वा सुराधिपः तामपृच्छत्, अयि शुभे किमेवं रोदिषि उच्यताम् इति। एतस्य पदपरिचयं भावार्थं च पश्यामः। भूमौ भूमि इति इकारान्तस्य स्त्रीलिङ्गशब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं। पृथिव्याम् इति अर्थः। पतितं पतित इति अकारान्तस्य पुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। अत्र पत धातुः कर्तरि क्त प्रत्ययः पतित इति प्रातिपदिकम् अस्ति। स्वपुत्रं स्वपुत्र इति अकारान्तस्य पुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। स्वपुत्रम् इति एकं समस्तं पदम् अस्ति। अस्य विग्रहः स्वस्य पुत्रः इति। अत्र षष्ठी तत्पुरुषः समासः अस्ति। तं स्वपुत्रं। दृष्ट्वा इति क्त्वान्तम् अव्ययम्। दर्शनं कृत्वा इति अर्थः। अत्र दृशधातुः क्त्वा प्रत्ययः अस्ति। सर्वधेनूनां सर्वधेनु इति उकारान्तस्य स्त्रीलिङ्गशब्दस्य षष्ठी विभक्तेः बहुवचनान्तं रूपम्। सर्वधेनूनाम् इति एकं समस्तं पदम् अस्ति। अस्य विग्रहः सर्वा धेनुः सर्वधेनुः इति। अत्र कर्मधारयः समासः अस्ति। तासां सर्वधेनूनां। मातुः मातृ इति ऋकारान्तस्य स्त्रीलिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपम्। जनन्याः इति अर्थः। सुरभेः सुरभि इति इकारान्तस्य स्त्रीलिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपम्। धेनूनां मातुः इति अर्थः। नेत्राभ्यां नेत्र इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः द्विवचनान्तं रूपम्। नयनाभ्याम् इति अर्थः। अश्रूणि अश्रु इति उकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपम्। आविरासन् आविस् इति अव्ययम्। अत्र अस इति परस्मैपदिनः धातोः कर्तरि लङ्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपम्। आगतानि इति अर्थः। सुरभेरिमां सुरभेः इमाम्। अत्र विसर्गसन्धिः अस्ति। इमाम् इदम् इति मकारान्तस्य सर्वनाम्नः स्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। अर्थात् अवस्थाम् अवस्थाम्। अवस्था इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। स्थितिम् इति अर्थः। सुराधिपः सुराधिप इति अकारान्तस्य पुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। इन्द्रः इति अर्थः। सुराधिपः इति एकं समस्तं पदम् अस्ति। अस्य विग्रहः सुराणाम् अधिपः इति। अत्र षष्ठी तत्पुरुषः समासः अस्ति। ताम् तद् इति
दकारान्तस्य सर्वनाम्नः स्त्रीलिङ्गशब्दस्य द्वितीयाविभक्तेः एकवचनान्तं रूपम् अर्थात् सुरभिम्। अपृच्छत् पृच्छ इति परस्मैपदिनः धातोः कर्तरि लङ् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् पृष्टवान् इति अर्थः। ऐ इति सम्बोधनवाचकम् अव्ययम् भोः इति अर्थः। शुभे शुभा इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य सम्बोधनस्य एकवचनान्तं रूपम् हे मङ्गले इति अर्थः। किम् इति प्रश्नार्थकम् अव्ययम् एवम् इति अव्ययम्। रोदिषि रुद इति परस्मैपदिनः धातोः कर्तरि लट् लकारस्य मध्यमपुरुषस्य एकवचनान्तं रूपम् रोदनं करोषि इति अर्थः। उच्यताम् वच इति परस्मैपदिनः धातोः कर्मणि लोट् लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् वदतु इति अर्थः। इति अव्ययम्। अधुना एतस्य भावावबोधनं पश्यामः। भूमौ पतितं स्वपुत्रं दृष्ट्वा सर्वधेनूनां मातुः सुरभेः नेत्राभ्याम् अश्रूणि आविरासन् इति वाक्ये आविरासन् इति क्रियापदम् अस्ति। आविरासन् अर्थात् आगतानि इति। अश्रूणि आगतानि। कस्याः नेत्राभ्याम् अश्रूणि आगतानि? मातुः सुरभेः नेत्राभ्याम् अश्रूणि आगतानि। अत्र मातुः इति विशेषणपदम् अस्ति। सुरभेः इति विशेष्यपदम् अस्ति। सुरभिः कासां माता आसीत्? सुरभिः सर्वधेनूनां माता आसीत्। सुरभिः कं दृष्ट्वा रोदनं कृतवती? सुरभिः पतितं स्वपुत्रं दृष्ट्वा रोदनं कृतवती। सुरभेः पुत्रः कुत्र पतितः आसीत्? सुरभेः पुत्रः भूमौ पतितः आसीत्। अत्र पतितम् इति विशेषणपदम् स्वपुत्रम् इति विशेष्यपदम् अस्ति। सुरभेः इमाम् अवस्थां दृष्ट्वा सुराधिपः ताम् अपृच्छत् इति वाक्ये किं क्रियापदम् अस्ति? सुरभेः इमाम् अवस्थां दृष्ट्वा सुराधिपः ताम् अपृच्छत् इति वाक्ये अपृच्छत् इति क्रियापदम् अस्ति। अपृच्छत् इति क्रियापदस्य कर्तृपदं किम् अस्ति? अपृच्छत् इति क्रियापदस्य सुराधिपः अर्थात् इन्द्रः इति कर्तृपदम् अस्ति। इन्द्रः कां पृष्टवान्? इन्द्रः सुरभिं पृष्टवान्। इन्द्रः सुरभिं किं पृष्टवान्? इन्द्रः सुरभिम् अयि शुभे किमेवं रोदिषि उच्यताम् इति पृष्टवान्। सुरभेः कीदृशीम् अवस्थां दृष्ट्वा इन्द्रः पृष्टवान्? सुरभेः दुःखपूर्णाम् अवस्थां दृष्ट्वा इन्द्रः पृष्टवान्। सुरभिः किमर्थं दुःखिता आसीत्? सुरभिः भूमौ पतितं स्वपुत्रं दृष्ट्वा दुःखिता आसीत्। अयि शुभे किमेवं रोदिषि इति वाक्ये रोदिषि इति क्रियापदस्य कर्तृपदं त्वम् इति अस्ति। यद्यपि अत्र वाक्ये त्वम् इति पदं नास्ति, तथापि मध्यमपुरुषस्य एकवचनस्य
त्वम् इति एव कर्तृपदं भवति। अयि शुभे किमेवं रोदिषि उच्यताम् इति वाक्ये अयि शुभे इति कीदृशं पदम् अस्ति? अयि शुभे किमेवं रोदिषि उच्यताम् इति वाक्ये अयि शुभे इति संबोधनवाचकं पदम् अस्ति। अयि शुभे इति संबोधनवाचकं पदं कस्यै प्रयुक्तम्? अयि शुभे इति संबोधनवाचकं पदं सुरभ्यै प्रयुक्तम्। एवं अस्मिन् भागे जननी तुल्यवत्सला इति अस्याः कथायाः अर्धं भागं पठितवन्तः। अग्रिमे भागे अस्याः कथायाः अग्रिमं भागं पठामः। तावत् धन्यवादः।